श्रीपितृस्तोत्रम् रुचिर्वाच। नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतम् देवैरपि तर्प्यन्ते ये श्राद्धेषु सदोत्तरैः। नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनुमैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः। नमस्येऽहं पितॄन् स्वर्गे सिद्धा सन्तर्पयन्ति तान् श्राद्धेषु दिव्यैर्सकलैर्रूपहारैरनुत्तमैः। नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमायन्ति किं पराम्। नमस्येऽहं पितॄन् मर्त्यैरर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टा लोकपुष्टिप्रदायिनः। नमस्येऽहं पितॄन् विप्रैरर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्रजापत्यप्रदायिनः। नमस्येऽहं पितॄन् वै तर्प्यन्ते रणवासिभिः वह्ने श्राद्धे यताहारैस्तपोनिधूतकल्मषैः। नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः ये संयात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः। नमस्येऽहं पितॄन् श्राद्धे राजन्यास्तर्पयन्ति तान् कव्यैरशेषैर्विधि वल्लोकद्वयफलप्रदान्। नमस्येऽहं पितॄन् वैश्यैरर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः। नमस्येऽहं पितॄन् श्राद्धे शूद्रैरपि भक्तितः सन्तर्प्यन्ते जगत्कृष्णं नाम्नाख्यातातिसुकालिनः। नमस्येऽहं पितॄन् श्राद्धे पातालेयमहासुरैः सन्तर्प्यन्ते सुधाहाराश्चत्यदम्भमदैः सदा। नमस्येऽहं पितॄन् श्राद्धे रच्यन्ते यदशातले भोगैरशेषैर्विधिर्वन् नागै कामानभीप्सुभिः। नमस्येऽहं पितॄन् श्राद्धे सर्पे सन्तर्पितान् सदा तत्रे विधिर्वन्मन्त्रभोग सम्पत्समन्वितैः। पितॄन् नमस्ये निवसन्ति साक्षात् ये देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारिपूज्यास्ते वै प्रतीच्छन्तु मयोपनीतम्। पितॄन् नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ता यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरा केशविमुक्तिहेतून्। पितॄन् नमस्ये दिव्ये च मूर्ता स्वधा भुजः काम्यफलाभिसन्धौ प्रदानशक्ता सकलेप्सितानां विमुक्तिता येनभिसंहितेषु। तृप्यन्तु ते श्रीमन्पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान्। सुरत्वमिन्द्रत्वमितोऽधिकं वा गजास्वरत्नानि महाग्रहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति। तृप्यन्तु तोऽस्मिन् पितरो न तूर्यैर्गन्धादिना पुष्टिमितो व्रजन्तु। येषां हुताग्नौ हविषा च तृप्तिर्ये भुञ्जति विप्रशरीरसंस्था ये पिण्डदानेन मुदं प्रयान्ति। तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च
कालेन साकेन महर्षिवर्ये सम्प्रीणतास्ते मुदमन्त्रयान्तु कव्यानि शेषाणि च यानि भीष्टान् यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धा बुभुज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतीर्चां माशान्तपूज्याभिवयेष्टकाशु ये वत्सरान्तेऽभ्युदये च पूज्या प्रयान्तु ते मे पितरोऽथ तुष्टिम् पूज्या द्विजानां कुमेन्दुभासो ये क्षत्रियाणां जलनार्कवर्णा तथा विशान्ते कनकावदाता नीलीप्रभाशूद्रजनश्च ये च तेऽस्मिन् समस्ता मम पुष्पगन्धा धूपाम्भुजोज्जादिनिवेदनेन तथा निग्रहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्यभितिप्तहेतुर्स्रन्ति कव्यानि सुभाहितानि तृप्त्याशये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षांसि भूतानि सुरास्तथोग्रा त्रीर्णार्षयन्तु त्वशिवं प्रजानाम् अद्यासुराणाममरेश पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निख्वाता बर्हिखद आज्याप्यासोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निख्वाता पितृगणा प्राचीं रक्षन्तु मे दिशम् तथा बर्हिखगः पान्तु याम्यां मे पितरश्चदा प्रतीचीनमाजपास्तद्वत् उदीचीमपि सोमपा रक्षो भूतिपिशाचेभ्यस्तथैवासुरदूषतः सर्वतः पितरो रक्षां कुर्वन्तु मम नित्यशः विश्वो विश्वभुगाराध्यो धर्मो धन्या शुभाननः भूदितो भूतिकृद्भूति पितॄणां च ये गणा इव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरघ्नः षड्मेते गणा स्मृता वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्ते ते च गणा स्मृता महान् महात्मा महितो महिमावान् महाबलः गणा पञ्च तथैवेति पितॄणां पापनाशना सुखदो धनदश्चान्यो धर्मदोऽन्यश्च भूदिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् एकत्रिंशत् पितृगणा येर्व्याप्तमखिलं जगत् एवात्र पितृगणास्तृप्यन्तु च मदाहितात् मार्कण्डेय उवाच एवं स्तुवस्तस्य तस्य तेजसो राशिरुस्थितः प्रादुर्बभूव सहसा गगनव्याप्तिकारकः तद्दृष्ट्वा सुमहत्तेजा समाच्छाद्य स्थितं जगत् जानुभ्यामवनिं गत्वा रुचिः स्तोत्रमिदं जगौ रुचिरुवाच अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिश्चयुस्तथा सप्तोर्षाणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमयुस्तथा तन्नमस्याम्यहं सर्वान् पितॄन् प्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्निर्नभस्तथा
द्यावा पृथिवीभ्योस्तथा नमस्यामि कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम् अग्निसोममयं विश्वं यद् एतदशेषतः ये च तेजसि ये चेति सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु सदा भुजः नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतं देवैरपि तर्प्यन्ते ये श्राद्धेषु सदोत्तरैः नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनुमैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धा सन्तर्पयन्ति तान् श्राद्धेषु दिव्यैर्सकलैर्रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमायन्ति किं पराम् नमस्येऽहं पितॄन् मर्त्यैरर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रैरर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्रजापत्यप्रदायिनः नमस्येऽहं पितॄन्ये वै तर्प्यन्ते रणवासिभिः वन्ये श्राद्धे यताहारैस्तपोनिधूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्ठिकैर्धर्मचारिभिः ये संयात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् श्राद्धे राजन्यास्तर्पयन्ति तान् कव्यैरशेषैर्विधि वल्लोकद्वयफलप्रदान् नमस्येऽहं पितॄन् वैश्यैरर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितॄन् श्राद्धे शूद्रैरपि भक्तितः सन्तर्प्यन्ते जगत्कृष्णं नाम्नाख्यातातिसुकालिनः नमस्येऽहं पितॄन् श्राद्धे पातालेयमहासुरैः सन्तर्प्यन्ते सुधाहाराश्चत्यदम्भमदैः सदा नमस्येऽहं पितॄन् श्राद्धे रच्यन्ते यदशातले भोगैरशेषैर्विधिर्वन् नागै कामानभीप्सुभिः नमस्येऽहं पितॄन् श्राद्धे सर्पे सन्तर्पितान् सदा तत्रे विधिर्वन्मन्त्रभोग सम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षात् ये देवलोकेऽथ वा तथान्तरिक्षे च सुरारिपूजास्ते वै प्रतीच्छन्तु मयोपनीतम् पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ता यजन्ति यानस्तमलैर्मनोर्भिर्
योगीश्वराकेशविमुक्तिहेतून् पितॄन्नमस्येद्दिव ये च मूर्ता स्वधा भुजः काम्यफलाभिसन्धौ प्रदानसक्ता सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु तृप्यन्तु ते श्रीमन्पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजास्वरत्नानि महाग्रहाणि सोमस्य ये रश्मिसुयैर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तोऽस्मिन् पितरो न तूर्यैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुताग्नौ हविषा च तृप्तिर्ये भुञ्जति विप्रशरीरसंस्था ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन साकेन महर्षिवर्ये सम्प्रीणतास्ते मुदमन्त्रयान्तु कव्यानि शेषाणि च यानि भीष्टान् यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धा बुभुज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतीर्चां माशान्तपूज्याभिवयेष्टकाशु ये वत्सरान्तेऽभ्युदये च पूज्या प्रयान्तु ते मे पितरोऽथ तुष्टिं पूज्या द्विजानां कुमेन्दुभासो ये क्षत्रियाणां जलनार्कवर्णा तथा विशान्ते कनकावदाता नीलीप्रभाशूद्रजनश्च ये च तेऽस्मिन् समस्ता मम पुष्पगन्धा धूपाम्भुजोज्जादिनिवेदनेन तथा निग्रहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्यभितिप्तहेतुर्स्रन्ति कव्यानि सुभाहितानि तृप्त्याशये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षांसि भूतानि सुरास्तथोग्रा त्रीर्णार्षयन्तु त्वशिवं प्रजानाम् अद्यासुराणाममरेश पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निख्वाता वर्हिखद आज्याप्यासोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निख्वाता पितृगणा प्राचीं रक्षन्तु मे दिशं तथा वर्हिखदः पान्तु याम्यां मे पितरश्चदा प्रतीचीनमाजपास्तद्वत् उदीचीमपि सोमपा रक्षो भूतिपिशाचेभ्यस्तथैवासुरदूषतः सर्वतः पितरो रक्षां कुर्वन्तु मम नित्यशः विश्वो विश्वभुगाराध्यो धर्मो धन्या शुभाननः भूदितो भूतिकृद्भूति पितॄणां च ये गणा इव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरग्नः षड्मेते गणा स्मृता वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्तेते च गणा स्मृता महान् महात्मा महितो महिमावान् महाबलः गणा पञ्च तथैवेति पितॄणां पापनाशना सुखदो धनदश्चान्यो धर्मदोऽन्यश्च भूदिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् 31 पितृगणा येर्व्याप्तमखिलं जगत् एवात्र पितृगणास्तृप्यन्तु च मदाहितात्
मार्कण्डेय उवाच एवं स्तुवस्तस्य तस्य तेजसो राशिरुस्थितः प्रादुर्बभूव सहसा गगनव्याप्तिकारकः तद्दृष्ट्वा सुमहत्तेजा समाच्छाद्य स्थितं जगत् जानुभ्यामवनिं गत्वा रुचिः स्तोत्रमिदं जगौ रुचिरुवाच अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिश्चयुस्तथा सप्तोर्षाणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमयुस्तथा तन्नमस्याम्यहं सर्वान् पितॄन् प्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्निर्नभस्तथा द्यावा पृथिवीभ्योस्तथा नमस्यामि कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम् अग्निसोममयं विश्वं यद् एतदशेषतः ये च तेजसे ये चेति सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु सदा भुजः नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतम् देवैरपि तर्प्यन्ते ये श्राद्धेषु सदोत्तरैः नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनुमैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धा सन्तर्पयन्ति तान् श्राद्धेषु दिव्यैर्सकलैर्रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमायन्ति किं पराम् नमस्येऽहं पितॄन् मर्त्यैरर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रैरर्चन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्रजापत्यप्रदायिनः नमस्येऽहं पितॄन्येवै तर्प्यन्ते रणवासिभिः वन्ये श्राद्धे यताहारैस्तपोनिधूतकल्मषैः नमस्येऽहं पितॄन् विप्रैर्नैष्टिकैः धर्मचारिभिः ये संयात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्येऽहं पितॄन् श्राद्धे राजन्यास्तर्पयन्ति तान् कव्यैरशेषैर्विधि वल्लोकद्वयफलप्रदान् नमस्येऽहं पितॄन् वैश्यैरर्चन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितॄन् श्राद्धे शूद्रैरपि भक्तितः
सन्तर्प्यन्ते जगत्कृष्णं नाम्नाख्यातातिसुकालिनः नमः श्रीहं पितॄन् श्राद्धे पातालेयमहाशुरैः सन्तर्प्यन्ते सुधाहाराश्चक्तदम्भमदैः सदा नमः श्रीहं पितॄन् श्राद्धे रच्यन्ते यदशातले भोगैरशेषैर्विधिर्वन् नागै कामानभिक्षुभिः नमः श्रीहं पितॄन् श्राद्धे सर्पे सन्तर्पितान् सदा तत्रे विधिर्वन्मन्त्रभोग सम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षात् ये देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारिपूजास्ते वै प्रतीच्छन्तु मयोपनीतम् पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ता यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरा केशविमुक्तिहेतून् पितॄन्नमस्ये दिव्ये च मूर्ता स्वधा भुजः काम्यफलाभिसन्धौ प्रदानशक्ता सकलेप्सितानां विमुक्तिता येनभिसंहितेषु तृप्यन्तु ते श्रीमन्पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजास्वरत्नानि महाग्रहाणि सोमस्य ये रश्मिषुैर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तोऽस्मिन् पितरो न तूर्यैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुताग्नौ हविषा च तृप्तिर्ये भुञ्जति विप्रशरीरसंस्था ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन साकेन महर्षिवर्ये सम्प्रीणतास्ते मुदमन्त्रयान्तु कव्यानि शेषाणि च यानि भीष्टान् यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धा बुभुज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतीर्चां मासान्तपूज्याभिवयेष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्या प्रयान्तु ते मे पितरोऽथ तुष्टिम् पूज्या द्विजानां कुमेन्दुभासो ये क्षत्रियाणां जलनार्कवर्णा तथा विशान्ते कनकावदाता नीलीप्रभाशूद्रजनश्च ये च तेऽस्मिन् समस्ता मम पुष्पगन्धा धूपाम्भुजोज्जादिनिवेदनेन तथा निग्रहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्यभितिप्तहेतुर्स्रन्ति कव्यानि सुभाहितानि तृप्त्याशये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षांसि भूतानि सुरास्तथोग्रा त्रीर्णार्षयन्तु त्वशिवं प्रजानाम् अद्यासुराणाममरेश पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निख्वाता वर्हिखद आजाप्या सोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निख्वाता पितृगणा प्राचीं रक्षन्तु मे दिशं तथा वर्हिखदः पान्तु याम्यां मे पितरश्चदा प्रतीचीनमाजपास्तद्वत् उदीचीमपि सोमपा रक्षो भूतिपिशाचेभ्यस्तथैवासुरदूषतः सर्वतः पितरो रक्षां कुर्वन्तु मम नित्यशः
विश्वो विश्वभुगाराध्यो धर्मो धन्याशुभाननः भूतितो भूतिकृद्भूति पितॄणां च ये गणा इव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरग्नः षड्मीते गणा स्मृता वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्तेते च गणा स्मृता महान् महात्मा महितो महिमावान् महाबलः गणा पञ्च तथैवेति पितॄणां पापनाशना सुखदो धनदश्चान्यो धर्मदोऽन्यश्च भूदिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् 31 पितृगणा येर्व्याप्तमखिलं जगत् एवात्र पितृगणास्तृप्यन्तु च मदाहितात् मार्कण्डेय उवाच एवं स्तुवस्तस्य तस्य तेजसो राशिरुस्थितः प्रादुर्बभूव सहसा गगनव्याप्तिकारकः तद्दृष्ट्वा सुमहत्तेजा समाच्छाद्य स्थितं जगत् जानुभ्यामवनिं गत्वा रुचिः स्तोत्रमिदं जगौ रुचिरुवाच अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिश्चयुस्तथा सप्तोर्षाणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमयुस्तथा तन्नमस्याम्यहं सर्वान् पितॄन् प्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्निर्नभस्तथा द्यावा पृथिवीभ्योस्तथा नमस्यामि कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम् अग्निसोममयं विश्वं यद् एतदशेषतः ये च तेजसे ये चेति सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु सदा भुजः नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतं देवैरपि तर्प्यन्ते ये श्राद्धेषु सदोत्तरैः नमस्येऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनुमैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धा सन्तर्पयन्ति तान् श्राद्धेषु दिव्यैर्सकलैर्रूपहारैरनुत्तमैः नमस्येऽहं पितॄन् भक्त्या येऽर्चन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिर्ऋद्धिमायन्तिकीं पराम् नमस्येऽहं पितॄन् मर्त्यैर्रर्चन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टा लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रैर्
रर्च्यन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्रजापत्यप्रदायिनः नमस्तेऽहं पितॄन्ये वै तर्प्यन्ते रणवासिभिः वन्ये श्राद्धे यताहारेस्तपोनिधूतकल्मषै नमस्तेऽहं पितॄन् विप्रैर्नैष्टिकैः धर्मचारिभिः ये संयात्मभिर्नित्यं सन्तर्प्यन्ते समाधिभिः नमस्तेऽहं पितॄन् श्राद्धे राजन्यास्तर्पयन्ति तान् कव्यैरशेषैर्विधि वल्लोकद्वयफलप्रदान् नमस्तेऽहं पितॄन् वैश्यैर्रच्यन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्तेऽहं पितॄन् श्राद्धे शूद्रैरपि भक्तितः सन्तर्प्यन्ते जगत्कृष्णं नाम्नाख्यातातिसुकालिनः नमस्तेऽहं पितॄन् श्राद्धे पातालेयमहासुरैः सन्तर्प्यन्ते सुधाहाराश्चक्तदम्भमदैः सदा नमस्तेऽहं पितॄन् श्राद्धे रच्यन्ते यदशातले भोगैरशेषैर्विधिर्वन् नागै कामानभीप्सुभिः नमस्तेऽहं पितॄन् श्राद्धे सर्पे सन्तर्पितान् सदा तत्रे विधिर्वन्मन्त्रभोग सम्पत्समन्वितैः पितॄन्नमस्ये निवसन्ति साक्षात् ये देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारिपूजास्ते वै प्रतीच्छन्तु मयोपनीतम् पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्तमूर्ता यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरा केशविमुक्तिहेतून् पितॄन्नमस्ये दिव्ये च मूर्ता स्वधा भुजः काम्यफलाभिसन्धौ प्रदानशक्ता सकलेप्सितानां विमुक्तिता येनभिसंहितेषु तृप्यन्तु ते श्रीमन्पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजास्वरत्नानि महागृहाणि सोमस्य ये रश्मिसुयैर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तोऽस्मिन् पितरो न तूर्यैर्गन्धादिना पुष्टिमितो व्रजन्तु येषां हुताग्नौ हविषा च तृप्तिर्ये भुञ्जति विप्रशरीरसंस्था ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन साकेन महर्षिवर्ये सम्प्रीणतास्ते मुदमन्त्रयान्तु कव्यानि शेषाणि च यानि भीष्टान् यतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्प गन्धा बुभुज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतीर्चां मासान्तपूज्याभिवयेष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्या प्रयान्तु ते मे पितरोऽथ तुष्टिम् पूज्या द्विजानां कुमेन्दुभासु ये क्षत्रियाणां जलनार्कवर्णा तथा विशान्ते कनकावदाता नीलीप्रभाशूद्रजनश्च ये च तेऽस्मिन् समस्ता मम पुष्पगन्धा धूपाम्भुजोज्जादिनिवेदनेन तथा निग्रहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्यभितिप्तहेतुर्
स्रन्ति कव्यानि सुभाषितानि तृप्त्याशये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षांसि भूतानि सुरास्तथोग्रा त्रीर्णार्षयन्तु त्वशिवं प्रजानाम् अद्यासुराणाममरेश पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निख्वाता वर्हिखद आजाप्या सोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निख्वाता पितृगणा प्राचीं रक्षन्तु मे दिशम् तथा वर्हिखदः पान्तु याम्यां मे पितरश्चदा प्रतीचीनमाजपास्तद्वत् उदीचीमपि सोमपा रक्षो भूतिपिशाचेभ्यस्तथैवासुरदूषतः सर्वतः पितरो रक्षां कुर्वन्तु मम नित्यशः विश्वो विश्वभुगाराध्यो धर्मो धन्या शुभाननः भूतितो भूतिकृद्भूति पितॄणां च ये गणा इव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरघ्नः षड्मीति गणा स्मृता वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्ते ते च गणा स्मृता महान् महात्मा महितो महिमावान् महाबलः गणा पञ्च तथैवेति पितॄणां पापनाशना सुखदो धनदश्चान्यो धर्मदोऽन्यश्च भूदिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् 31 पितृगणा येर्व्याप्तमखिलं जगत् एवात्र पितृगणास्तृप्यन्तु च मदाहितात् मार्कण्डेय उवाच एवं स्तुवस्तस्य तस्य तेजसो राशिरुस्थितः प्रादुर्बभूव सहसा गगनव्याप्तिकारकः तद्दृष्ट्वा सुमहत्तेजा समाच्छाद्य स्थितं जगत् जानुभ्यामवनिं गत्वा रुचिः स्तोत्रमिदं जगौ रुचिरुवाच अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिश्चयुस्तथा सप्तोर्षाणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमयुस्तथा तन्नमस्याम्यहं सर्वान् पितॄन् प्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्निर्नभस्तथा द्यावा पृथिवीभ्योस्तथा नमस्यामि कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वायंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्नहम् अग्निसोममयं विश्वं यद् एतदशेषतः ये च तेजसि ये चेति सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु
प्रसीदन्तु सदा भुजः।